अभिभूरोम् गायत्री मावाहयामि सावित्री मावाहयामि सरस्वती मावाहयामि छन्दऋषि नावाहयामि श्रिय मावाहयामि गायत्र्या गायत्री छन्दो विश्वामित्र ऋषिः सविता देवता अग्निर्मुखम् ब्रह्माशिरः विष्णुर्हृदयगुम् रुद्रशिखा पृथिवी योनिः प्राणापान व्यानोदान समाना सप्राणा श्वेतवर्णा सांख्यायन सगोत्रा गायत्री चतुर्विंशत्यक्षरा त्रिपदा षट्कुक्षिः पंचशीर्ष उपनयने विनियोग ओं भूः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यम् ओं तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापः ज्योतिरसः अमृतं ब्रह्मा भूर्भुवस्सुवरो तत्सवितुर्वरेण्यग् स्वाहा भर्गो देवस्य धीमहि स्वाहा धियो यो नः प्रचोदयात् स्वाहा आपोहिष्ठा मयो भुवः तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसः तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवः यस्य क्षयाय जिन्वथ आपो जनयथाचनः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापः ज्योतिरसः
अमृतं ब्रह्म अमृतं ब्रह्म भूर्भुवस्सुवरो भूर्भुवस्सुवरो मम मम उपात्त दुरितक्षयद्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थम् प्रातः सन्ध्याङ्ग यथाशक्ति गायत्री महामन्त्रजपं करिष्ये ॐ तत्सवितुः ब्रह्मात्मने अङ्गुष्ठाभ्यां नमः वरेण्यं विष्णुवात्मने तर्जनीभ्यां नमः भर्गो देवस्य रुद्रात्मने मध्यमाभ्यां नमः धीमहि सत्यात्मने अनामिकाभ्यां नमः धियो यो नः ज्ञानात्मने कनिष्ठिकाभ्यां नमः प्रचोदयात् सर्वात्मने करतलकर पृष्ठाभ्यां नमः तत्सवितुः ब्रह्मात्मने हृदयाय नमः वरेण्यं विष्णुवात्मने शिरसे स्वाहा भर्गो देवस्य रुद्रात्मने शिखायै वषट् धीमहि सत्यात्मने कवचाय हुम् धियो यो नः ज्ञानात्मने नेत्रत्रयाय वौषट् प्रचोदयात् सर्वात्मने अस्त्राय फट् भूर्भुवस्सुवरोमिति दिग्बन्धः ध्यानम् मुक्ताविद्रुम हेमनील धवलच्छायैः मुखैः तीक्ष्णैः युक्तामिन्दु निबद्धरत्नमकुटाम् तत्त्वार्ध वर्णात्मिकाम् गायत्रीम् वरदाभयाम् अंकुशकशाः शुभ्रम् कपालम् गदाम् शङ्खम् चक्रम् अधारविन्द युगलम् हस्तैः वहन्तीम् भजे यो देवः सवितास्माकम् धियो धर्मादि गोचराः प्रेरयेत् तस्य यद्भर्गः तद्वरेण्यम् उपास्महे गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः सुमुखम् सम्पुटं चैव विततं विस्तृतं तथा द्विमुखं त्रिमुखं चैव चतुः
పంచముఖం తథా పంచముఖం తథా షణ్ముఖోధో షణ్ముఖోऽధో ముఖం చైవ ముఖం చైవ వ్యాపికామంజలికం తథా వ్యాపికామంజలికం తథా శకటం శకటం యమపాశం చ యమపాశం చ గ్రథితం గ్రథితం సమ్ముఖోన్ముఖం సన్ముఖోన్ముఖం ప్రలంబం ప్రలంబం ముష్టికం చైవ ముష్టికం చైవ మత్స్యః మత్స్యః కూర్మవరాహకం కూర్మవరాహకం సింహాక్రాంతం సింహాక్రాంతం మహాక్రాంతం మహాక్రాంతం ముద్గరం ముద్గరం పల్లవం తథా పల్లవం తథా ఏతే ముద్రాః ఏతే ముద్రాః చతుర్వింశాః చతుర్వింశాః గాయత్ర్యాః గాయత్ర్యాః సుప్రతిష్ఠితాః సుప్రతిష్ఠితాః. ఇప్పుడు గాయత్రి జపం చేయండి. ఓం భూర్భువస్సువః